रम्यः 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 श्रावणमासः रमणीया तस्य पूर्णिमा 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 आयोज्यते संस्कृतदिवसः विश्वे अस्य गरिमा रम्यः श्रावणमासः रमणीया तस्य पूर्णिमा रम्यः श्रावणमासः रमणीया तस्य पूर्णिमा गायन्ति केचन श्लोकान् केचन गायन्ति मन्त्रा गायन्ति केचन श्लोकान् केचन गायन्ति मन्त्रा मिलित्वा सर्वै गीयते इत्थं तु संस्कृतमहिमा रम्यः श्रावणमासः रमणीया तस्य पूर्णिमा आयोज्यते संस्कृतदिवसः विश्वे अस्य गरिमा रम्यः श्रावणमासः रमणीया तस्य पूर्णिमा रम्यः श्रावणमासः रमणीया तस्य पूर्णिमा रम्यः श्रावणमासः प्रतियोगिताः क्रियन्ते शिक्षालयेषु विविधाः रम्यः श्रावणमासः रमणीया तस्य पूर्णिमा आयोज्यते संस्कृतदिवसः विश्वे अस्य गरिमा रम्यः श्रावणमासः रमणीया तस्य पूर्णिमा रम्यः श्रावणमासः रमणीया तस्य पूर्णिमा रम्यः श्रावणमासः शास्त्राणि गायन्ति गाथामस्याः रम्यः श्रावणमासः रमणीया तस्य पूर्णिमा आयोज्यते संस्कृतदिवसः विश्वे अस्य गरिमा रम्यः श्रावणमासः रमणीया तस्य पूर्णिमा रम्यः श्रावणमासः रमणीया तस्य पूर्णिमा अकादमी तथैव संस्कृत भारती जनभाषा भवेत् एवम् जनभाषा भवेदीयम् यतन्ते नेकाः संस्थाः रम्यः श्रावणमासः रमणीया तस्य पूर्णिमा आयोज्यते संस्कृतदिवसः विश्वे अस्य गरिमा रम्यः श्रावणमासः रमणीया तस्य पूर्णिमा रम्यः श्रावणमासः रमणीया तस्य पूर्णिमा रम्यः श्रावणमासः रचयिता जय भगवान् रचयिता जय भगवान् ॐ पालगुरौ च श्रद्धा रम्यः श्रावणमासः रमणीया तस्य पूर्णिमा आयोज्यते संस्कृतदिवसः विश्वे अस्य गरिमा रम्यः श्रावणमासः
रमणीया तस्य पूर्णिमा, रम्यः श्रावणमासः रमणीया तस्य पूर्णिमा।